व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च श्री डॉक्टर राजकुमारः। एतस्मिन् अमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य द्वितीयपादस्य व्याख्यानं चलति। तत्रादौ लटः शत्रुस्थान च प्रथमा समानाधिकरणे इति सूत्रस्य व्याख्यानं भविष्यति। पूर्वदिने वर्तमाने लट् इति सूत्रस्य व्याख्यानं जातमासीत्। तत्र वर्तमाने लट् इति सूत्रे विचारपरम्परायां कथं तत्र क्रियायाः दर्शनं न भवति, प्रत्यक्षं न भवति इति विषये एकः श्लोकः तत्र कथितः वर्तते। विशस्य बाला इव दह्यमाना न लक्ष्यते विकृतिः सन्निपाते अस्तीति तां वेदयन्ते त्रिभावाः सूक्ष्मैः भावो नुमितेन गम्यः। तात्पर्यम् इदमस्ति। विषम नाम मृणाल सूत्रम वर्तते। तो विषस्य वाला विषे दह्यमाना अपि तत्र विषम प्रत्यक्षं न भवति। अत्यंत सूक्ष्मत्वात् अपि प्रत्यक्षं दह्यमानत्वेन न निश्चीयते। अपि तु अनुमानेन तथैव विषान्तर्गतत्वात् दाहे तेषामपि दाहः प्रतीयते। एवमेव तत्र कारकाणां सन्निपाते सति यद्यपि एकैकक्षणे क्रियाविशेषलक्षणा विकृतिः प्रत्यक्षेण तत्र न ज्ञायते न लक्ष्यते, तां विकृतिं त्रिभाव अस्ति इति जनाः विज्ञाः तत्र निश्चिन्वन्ति। त्रिभावा के वर्तन्ते। त्रिषु कालेषु भावः भावना येषां ते त्रिभावाः योगिनः। योगिनः त्रिभावः कथ्यन्ते। कथं? त्रिषु कालेषु येषां भावना भवति कालत्रयं ते साक्षात् कुर्वन्ति इति कृत्वा ये ते त्रिभावाः योगिनः ते भावनावशेन त्रीनपि कालान् तत्र योगज शक्त्या ते प्रत्यक्षेण जानन्ति, गृह्णन्ति। इयं या क्रिया सा अत्यंत सूक्ष्मा वर्तते। कथं सा सूक्ष्मा? तत्र अनेक्षण समूहात्मिका या धातुवाच्या क्रिया वर्तते। सा क्रिया तत्र एक कालावच्छेदेन असन्निधानात् तस्य प्रत्यक्षतः ज्ञानं न भवितुमर्हति इति कृत्वा अत्र सा क्रिया अनुमानेनैव गीयते, तत्र अनुमानेनैव ज्ञायते। अतएव अत्र कैयटः एतस्य तात्पर्यं वदति। अनेकक्षणसमूहात्मकस्य धातुवाच्यस्य अर्थस्य क्रियारूपस्य युगपद असन्निधानात् अनुमीयते, अर्थात् अनुमानेनैव तस्य ज्ञानं भवति इत्यर्थः। इत्थं तत्र कालविषये अत्र भगवता भाष्यकारेण
भाष्य ग्रंथस्य व्याख्यात्रा कैयटेन च एतस्य ज्ञानं तत्र कारितम्। अधुना लटः शतृशानचः प्रथमा समानाधिकरणे इति सूत्रस्य व्याख्यानं वयं जानीमः। तत्रादौ काशिका ग्रंथे तस्य व्याख्यानं कीदृशं वर्तते इति वयं पश्यामः। काशिकाकारः कथयति लटः शतृशानचौ इत्येतौ आदेशौ भवतः। लटः स्थाने, तो लट इत्यत्र स्थानषष्ठी, तस्य स्थाने एव इति सूत्रेण अत्र स्थाने इत्यस्य सम्बन्धः भवति। तेन लटः स्थाने शतृशानचौ इत्येतौ आदेशौ भवतः अप्रथमान्तेन चेत् तस्य सामानाधिकरण्यं भवति। यथा अत्र पचन्तं देवदत्तं पश्य इति उदाहरणं वर्तते। देवदत्त्र यज्ञदत्तः, हे यज्ञदत्त पचन्तं देवदत्तं पश्य, या त्वं यज्ञदत्त पचन्तं देवदत्तं पश्य इति वक्तुं शक्यते। अत्र प्रथमा भवति देवदत्तं, प्रथमा भवति अत्र यज्ञदत्त या तत्पदवाच्यः यज्ञदत्तादिः। अत्र सामानाधिकरण उभयो नास्ति, तो असमानाधिकरणं वर्तते इति कृत्वा अत्र यः पच धातुः वर्तते तत्र अत्र शत्रुप्रत्ययः भवति। तेन तृतीयैकवचने पचन्तं देवदत्तम् इति रूपं भवति। अप्रथमान्तेन चेत् तस्य सामानाधिकरणं भवति इति तस्य पचमानं देवदत्तं पश्य तथा वर्तते। अत्र कुत्र शानच प्रत्ययः लट कुच शानज इति आदेशः लटः स्थाने भवतु, कुत्र च शत्र इत्यादेशः भवतु इति विषये अपि कश्चन प्रश्नः उदेति। तस्य विषये एतदेव ज्ञेयं यत् यदा सः धातुः परस्मैपदी भवति तदा तत्र शत्र प्रत्ययः, यदा आत्मनेपदी भवति तदा तत्र शानच प्रत्ययः। अत्र किं प्रमाणं? यत् शानच प्रत्यय शानच इति आदेशः लटः स्थाने तत्र धातोः आत्मनेपदिनः धातुः भवतु इति विषये तत्र सूत्रमेव वर्तते। यत् तस्य विषये तत्र उक्तं वर्तते यत् तङ्गानावात्मनेपदं तंग प्रत्याहारः शानच कानच इत्येतौ आदेशौ लटः स्थाने यदा भवन्ति तदा तेषाम् आत्मनेपद इति संज्ञा भवति। यथा आत्मनेपद विषये एतनयोः प्रवृत्तिर्जायते इत्यर्थः। तेन अत्र पच धातुः उभयपदी वर्तते। यदा परगामी कर्तृ तत्र क्रियाफलं भवति तदा अत्र परस्मैपद संभावनायाम् अत्र शत्रु प्रत्ययः भवति। एवमेव कर्तृगामी फले फल संभावनायाम् अत्र पच धातोः अत्र लटः स्थाने अत्र शानच प्रत्ययः भवति। पचमानं देवदत्तं पश्यति भवति। पचता कृतं पचमानेन कृतम् अत्र तृतीयान्तस्य रूपं वर्तते। अप्रथमा समानाधिकरण इति किं? देवदत्तः पचति। अत्र पच धातोः देवदत्तस्य अत्र समानाधिकरणं वर्तते, असमानाधिकरणं न वर्तते। लट् इति वर्तमाने पुनः लट् ग्रहणम् अधिक विधानार्थं, यतो हि वर्तमाने लट् इति सूत्रम् इत्यतः प्राग् वर्तते, तस्मादेव लट् इत्यस्य अनुवृत्तिः स्यात्। पुनः लटः शतृशानचः प्रथमा समानाधिकरण इति सूत्रे लटः ग्रहणं किमर्थं कृतं वर्तते? तो लट् इति वर्तमाने पुनः लट् ग्रहणम् अधिक विधानार्थं क्वचित् प्रथमा समानाधिकरणेऽपि भवति, क्वचित् इष्टस्थले प्रथमा समानाधिकरणेऽपि शत्रु प्रत्ययः भवति। यथा सन् ब्राह्मणः, अस्ति ब्राह्मणः, विद्यते ब्राह्मणः, विद्यमानो ब्राह्मणः, जुह्वन् जुहोति, अधीयानः अधीते एवं रूपेण अत्र क्वचित्
प्रथमा सामानाधिकरणेपि भवति। मांग योगे अत्र मांग योगेपि तत्र शत्रि प्रत्ययः भवति, सानच् प्रत्ययः भवति, न मापचन मापचमाना इत्यपि जायते। केचित् विभाषा ग्रहणम् अनुवर्तयन्ति नन्नोर्विभाषा इति। केचन कथयन्ति लटः शत्रि सानच प्रथमा समानाधिकरण इति सूत्रे नन्नोर्विभाषा इत्यस्मात् सूत्रात् विभाषा इत्यस्य मण्डूकप्लुति न्यायेन अनुवृत्तिर्भवति इति कृत्वा सा च व्यवस्थिता वर्तते। तो हि अत्र व्यवस्थित विभाषा, तो क्वचित् विभाषा भवति क्वचित् न भवति इति कृत्वा सा च व्यवस्था। तत्र यथा दर्शनं प्रयोगः नेतव्यः, यथा दर्शनं यथा यत्र यादृशः प्रयोगः यत्र दृश्यते तद्रीत्या तत्र तादृशः प्रयोगः तत्र विचारणीयः भवति। एवं रूपेण काशिका ग्रन्थे अयं विचारः लटः शत्रि सानच प्रथमा समानाधिकरण सूत्रस्य वर्तते। अत्र भाष्ये कीदृशः विचारः समागतः इति तावत् वयं विचारयामः। भाष्यकार विचारावसरे अत्र वार्तिकं भवति, प्रथमं वार्तिकम् एतत् सूत्रस्य लस्या प्रथमा समानाधिकरणेनायोगादादेशानुपत्तिर्यथान्यत्र। लस्य अप्रथमा समानाधिकरणेन अयोगात्, यतो हि केवलं लकारस्य क्वचित् प्रयोगः न वर्तते। यदा लकारस्य केवलः प्रयोगः कुत्रापि नास्ति तर्हि यस्य अप्रथमा समानाधिकरणेन असंबन्धात् आदेशानुपत्तिः यथान्यत्र, अर्थात लकारस्य अप्रथमा समानाधिकरणेन असंबन्धात् अत्र क्षत्रियः आदेशः लटास्थानिकः, शानच्यः आदेशः उभयोः आदेशयोः अनुपत्तिः भवेत्। यथा अन्यत्रापि तथा दृश्यते तद् यथा अन्यत्रापि लस्य असमानाधिकरणेन योगः न भवति। अन्यत्र को अन्यत्र लङि अपचत ओदनम देवदत्तः, देवदत्तः ओदनम अपचत। अत्रापि लग विषय तादृशी स्थिति वर्तते, तो प्रथमा समानिक योगो न भवति, अत्रापि प्रथमा समानिक योगः नास्ति। अतः अत्र कथं भवेत् एतद् विषये कैयटः किंचित् सम्यक्तया प्रतिपादयति। लस्येति इति प्रतीकमादाय, भाष्य प्रतीकमादाय इह अयं लकारः लः कर्मे च भावे च इति कर्तृकर्मणोः विधीयमानः गुणभूते क्रियां प्रति कर्तृकर्मणि प्रतिपाद्यते। कर्तृकर्मणि उभये प्रतिपाद्यते, अर्थात कर्तरि भवति कर्मणि भवति। तथा च पचति ओदनं देवदत्तः, अत्र कर्तरि प्रत्यय कृते सति पचति ओदनं देवदत्तः इति भवति। एवं कर्मणि प्रत्यय कृते सति ओदनः पच्यते देवदत्तेन इति क्रिया प्रधानत्वात् क्रियांतरयोगाभावात् शक्त्यन्तरावेशाभावः, अर्थात पचति ओदनं देवदत्तः ओदनः पच्यते देवदत्तेन इति क्रिया प्रधानत्वात् उभयत्र क्रियायाः प्राधान्यं वर्तते। क्रियांतरयोगाभावात्, क्रियांतर अन्यः क्रियायाः अत्र सम्बन्धोऽपि नास्ति, तो क्रियांतरयोगाभावात् शक्त्यन्तरावेशाभावः, शक्त्यन्तरस्य आवेशस्यापि अभावो भवति, सा शक्तिर्भिन्ना वर्तते। अत्र तु तथा नास्ति। अन्ये तु कृतः प्राधान्येन, अन्ये तु अत्र अन्ये तु इत्यादि कथयति कृतः प्राधान्येन कर्तादीनि प्रतिपाद्यते। कृतः प्राधान्येन कर्तादि, कृतः कृत प्रत्ययः प्राधान्येन कर्म करण इत्यादीनाम् अर्थानां प्रतिपादनं कुर्वन्ति। तथा च क्रियांतरयोगे शक्त्यन्तरावेशो भवति। अन्याः क्रियायाः सम्बन्धे सति तत्र अर्थोऽपि भिन्नः भवति, शक्त्यन्तरावेशः भवति। यथा पाचकं पश्य पक्वेन तृप्तः, अत्र उभयत्र भिन्नः भिन्नः तत्र स्वरूपविशेषः वर्तते। पाचकं पश्य इत्यत्र पच धातुः, पक्वेन तृप्तः इत्यत्र तत्रापि भिन्नः विषयः वर्तते। ततश्च लङ्गादिवत् लटोपि क्रियांतर योगाभावात् द्वितीयादिनुपत्त्या
द्वितीयानुपत्तौ अप्रथमान्तेन समानाधिकरण्यं नोपपद्यते। लङादिवत् लटोपि यथा लङ् प्रत्याहारः लङ् लकारः अत्र क्रियान्तरयोगात् द्वितीयाद्यनुपत्तौ अप्रथमान्तसमानाधिकरण्येन नोपपद्यते, तथैव लट् लकारोपि अन्याः क्रियायाः योगाभावात् द्वितीयाद्यनुपत्तौ अप्रथमान्तेन सामानाधिकरणं न सम्पद्यते इति अत्र कथितवान् भाष्यकारः। कैयटस्य तादृशस्य व्याख्यानं कृतवान्। योगः इति चेत् अन्यत्रापि योगः स्यात्। यदा ओ योग इति शब्दस्य कथनम् अत्र भवति तर्हि योगानां सम्बन्धः सः सम्बन्धः यथा अत्र भवति तथा अन्यत्रापि भवितुमर्हेत्। योगः इति चेत् अन्यत्रापि योगः स्यात्। एतस्य वार्तिकस्य व्याख्यानं भाष्यकारः विदधाति। अथ मतमेतत् भवति योगः, योगानां सम्बन्धः भवति, अन्यत्रापि योगः स्यात्, सः सम्बन्धः अन्यत्रापि भवति। को अन्यत्र? लङि अपचत् ओदनं देवदत्तः अत्र भवति तथा। तो तत्र अपचत् ओदनं देवदत्तं पश्य इत्यादि प्रसज्येते इत्यस्य प्राप्तिः स्यात्। तो शतरीव लङ्ग्यपि लकारात् कर्तुः प्राधान्यं स्यात् इति भावः। तो शत्रि प्रत्यये सति यथा तत्र स्थितिर् भवति तथा अत्रापि प्राधान्यं स्यात्। यद्यपि अंतरंगा प्रथमा तथा प्रधानारोधेन बलवती द्वितीयैव भवति। यद्यपि अत्रापि अंतरंगा तत्र यद्यपि अत्र अंतरंगा प्रथमा तथा प्रथमानुरोधेन अत्र बलवती द्वितीयैव भवति, अन्या न भवति। अग्रे तत्र भाष्यग्रन्थः वर्तते। न क्वचित् योग इति कृत्वा अतः सर्वत्र योगेन भवितुम्, अर्थात एकत्र क्वचित् संबंधः वर्तते इति कृत्वा सर्वत्र एतस्याः संबंधः तादृशः वर्तते इति अत्र किमपि कथनं न करणीयम्। न कश्चित् योगः कृत्वा अतः सर्वत्र योगः भवति। क्वचित् वा अप्रयोग इति कृत्वा सर्वत्र योगेन, क्वचित् में कस्मिंश्चित् स्थले वा इति प्रयोगः वर्तते। एवमेव तत्र अग्रे विचारः भवति यत् क्वचित् वा अयोग इति कृत्वा सर्वत्र अयोगेन, क्वचित् तत्र सम्बन्धः भावः इति कृत्वा सर्वत्र सम्बन्धः भावः भवति इत्यपि भवति दृश्यते। तद् यथा समानम् ईहमानानां चाधीयनानां केचित् अर्थः युज्यन्ते अप्रेण। समानम् ईहमानानां तत्र समान रूपेण ये चेष्टावन्तः सन्ति, अध्ययनं वा कुर्वन्ति, केचित् अर्थैः युज्यन्ते। एवं अत्र उच्यते यत् अत्र समानम् ईहमानानां चाधीयानां च केचित् अर्थैः युज्यन्ते अप्रेण, केचित् अर्थैः सम्बध्यन्ते, केचित् न सम्बध्यन्ते। एतस्य किं कारणं वर्तते? न चेदानीं कश्चित् अर्थवान् इति कृत्वा सर्वैः अर्थविद्भिः भवितव्यो। यत् क्वचित् सामानादि समानम् ईहमानानां अभिलषमाणानां चाधीयानानां तादृशध्ययनं कर्तॄणां केचित् अर्थैः युज्यन्ते, अर्थात केचित् तस्य तात्पर्यम् अवगच्छन्ति, केचित् नावगच्छन्ति। केचित् अर्थैः युज्यन्ते अपरेण न चेदानीं कश्चित् वा इति कृत्वा सर्वैः अर्थविद्भिः शक्यं भवितुम्। एकः कश्चन तत्र बोद्धः सञ्जातः, सर्वे तथैव बोद्धारः भवन्तु इति न वक्तुं शक्यते। अग्रे अत्र विचारः भवति न चेदानीं कश्चित् वा इति कृत्वा सर्वैः अर्थविद्भिः शक्यं भवितुम्। कश्चन धनी सञ्जातः, सर्वे धनिनः एव भवन्तु इति न वक्तुं शक्यते। कश्चित् वा अनर्थकः इति सर्वे अनर्थकैः भाव्य इत्यपि न वक्तुं शक्यते। तत्र किमस्माभिः कर्तुं शक्यम्?
एवं अग्रे तत्र विचार्यते न चेदानीं कश्चित् अर्थवन्तः सर्वैः अर्थविदयतः कश्चन एकः अर्थवान् वर्तते सर्वे अर्थवन्तः वर्तन्ते इति न वक्तुं शक्यते। अग्रे तावत् तत्र विचारः भवति शक्यं भवति कश्चित् वा अनर्थकः इति सर्वैः अनर्थकैः। अग्रे तत्र विचारः भवति यत् न चेदानीं कश्चित् सर्वैः अनर्थविद्भिः शक्यं भवितुं कश्चित् वा अनर्थकः इति सर्वे अनर्थकैः। कश्चित् एकः अनर्थकः भवति सर्वेपि अनर्थकाः भवति इत्यपि न। तत्र किमस्माभिः शक्यं कर्तुं यत् लटः अप्रथमाकरणेन योगः भवति लङः न भवति। कथं भवति उच्यते स्वाभाविकमेतत् एतत् स्वाभाविकी क्रिया वर्तते तो स्वाभाविकतया तथा भूतुमर्हति। अत्र विषये अन्यं परिहारं प्रस्तौति भगवान् भाष्यकारः कथति अथवा आदेशेन सामानाधिकरणं दृष्ट्वा अनुमानात् गन्तव्यं प्रकृतेरपि सामानाधिकरणं भवति। आदेशेन सह सामानाधिकरणं तस्य भवति अर्थात् लटः तत्र स्थाने आदेशः भवति तत्र विषये उक्तं भवति अग्रे तत्र उच्यते अथवा आदेशेन सामानाधिकरणं दृष्ट्वा अनुमानात् गन्तव्यं प्रकृतेरपि सामानाधिकरणं भवति तद्यथा द्वयं धूमं दृष्ट्वा अग्निरत्र गम्यते त्रिविष्टब्धकं दृष्ट्वा परिव्राजते। आदेशेन अपि सामानाधिकरणं दृश्यते। अत्र आदेशः शत्रुप्रत्ययः शत्रि इत्यादेशः शालिच् इत्यादेशः उभयो विधानौ लटः स्यायि भवति कर्तव्य भवति इति कृत्वा अत्र तिङ्भाविनः लकारस्य गुणभूतकर्ताद्यादिनिविधानं शत्रादिविषयस्य तु क्रियोपसर्जनत् कार्यत्रयः तत्र एवं अथवा आदेशेन सामानाधिकरणं दृष्ट्वा अनुमानात् गन्तव्यं तत्र अथवा सामानाधिकरणं दृष्ट्वा अनुमानात् प्रकृतेरपि सामानाधिकरणं भवति तद् यथा एतत् धूमं दृष्ट्वा अग्निरत्र गम्यते। पर्वतौ अश्विनी धूमरेखां कश्चन पश्यति तस्य व्याप्तेः स्मरणं भवति यत्र धूमस्तत्र तत्र अग्निः। पुनः तत्र पर्वतस्थले अविच्छिन्नां धूमरेखां पश्यति तदा तस्य व्याप्तिस्मरणं भवति यत्र धूमस्तत्र वह्निः। अत्र अयं पर्वतः यतो हि धूमवान् अतो वह्निमान् अतः अत्र वह्निमान् पर्वतः इत्यकारः अनुमतिः सामान्य भवति। अग्रे तावत् इत्येवमेव त्रिविष्टब्धकं दृष्ट्वा परिव्राजते। त्रिविष्टकं नाम तत्र त्रिदण्डः वर्तते तो त्रिदण्डं दृष्ट्वापि सा तथा अनुपुनोति यत् अयं तत्र परिव्राजकः धूमं दृष्ट्वा अग्निरत्र इति गम्यते। अग्निः अत्र तस्मिन् अस्ति अग्निः वर्तते इति वयं वक्तुं शक्यते। अग्रे तावत् अत्र एतस्मिन् विषये कथयति। अग्रे तावत् अत्र विचार्यते विषमः उपन्यासः। अत्र अग्रे अग्रिमभाष्य व्याख्यानात् पूर्वम् अत्रत्य यः कैयटग्रन्थः सः अवलोकनीयः वर्तते। कैयटः कथि सिद्धानां शब्दानाम् इदम् अन्वाख्यानं प्रवृत्तम्। सिद्धानां शब्दानाम् इदम् अन्वाख्यानं प्रवृत्तं वर्तते। तत्र पचन्तं देवदत्तं पश्य इत्यादि प्रयोगदर्शनात् स्थानिनः अपि लटः प्रक्रियार्थं सन्निपात निवाहार्थं तो अग्रे अत्र
उच्यते निषिद्धानां शब्दानाम् इदम अन्वाख्यानं प्रवृत्तं सिद्धानां शब्दानाम् इदम अन्वाख्यानं प्रतिरूपेण ज्ञान प्रवृत्तं तत्र पचन्तं देवदन्तविषित्य प्रयोग दर्शनात् स्थानिनः लटः प्रक्रियार्थं विहितस्य अप्रथमा समाधकस्य अनुमीयते अप्रतिकारणेन अनुमीयतस्य अनुमानं भवति एवं एतस्य तात्पर्यम् अतएव अत्र विहितः विचारः वर्तते अनेन प्रक्रियार्थः कल्पितानाम् अबोधकम् इत्यपि तत्र दर्श्यते भाष्यकारः कथयति अयम् उपन्यासः विषमः प्रत्यक्षः तेन अग्निधूमयोः विसम्बन्धः कृतो भवति अग्निधूमयोः यः सम्बन्धः सः तत्र प्रत्यक्षः भवति वै प्रत्यक्षत्वात् अन्मीयबलयोर्यस्त्वम् अन्यथा तथाचार्य प्रत्यक्षं च एवमेव अग्रे तत्र विचारः भवति यत् विषमः उपन्यास इत्यत्र प्रत्यक्षः तेन अग्निधूमयोः अभिसम्बन्धः कृतो भवति त्रिविष्टब्धकमिव तत्र प्रत्यक्षः तेन अग्निधूमयोरपि सम्बन्धः कृतः भवति त्रिविष्टब्धकपरिव्राजकयोश्च यथा च प्रत्यक्षः अग्निधूमयोः अभिसम्बन्धः यतो यत्र तत्र अग्निः दृश्यते एवं त्रिविष्टब्धकपरिव्राजकयोश्चापि सम्बन्धः यः वर्तते सोऽपि विषमः वर्तते एवं अत्र विचारः संजातः अग्रे तावत् विचार्यते त्रिविष्टब्धकपरोवृत्त अत्र त्रिविष्टब्धपरिव्राजको त्रिविष्ट अत्र ननु तद्विदेशस्थस्यापि दृष्ट्वा अध्यवस्यति अग्निरत्र परिव्राजकोऽत्र अर्थात विशेष विदेशस्थस्यापि विदेशस्थमपि दृष्ट्वा अध्यवस्यति विदेशस्थितः अर्थात यस्मिन् देशे तत्तेषात् भिन्नः तत्र एवं विद्विदेश तद्विदेशस्थस्यापि अनुभवस्य अग्रे अत्र तावत् विचारः भवति यत् कथम् एतस्य ज्ञानं भवति तद्विशेषस्थस्यपि तद्विशेषस्थमपि अत्र विशेषः यः भवति अवशिष्टः तं दृष्ट्वा अध्यवस्यति यत्र अग्निरत्र वर्तते परिव्राजकः नास्ति एवम् अत्र विचारणीयमस्ति अग्रे तावत् विचारं प्रस्तौति तत्र तावत् यथा उच्यते भवति प्रत्यक्षात् अनुमीय बलीयस्त्वं तो अनुमान बलीयस्तत्वं तत् प्रत्यक्षादेव भवति तद् यथा अलात चक्रं प्रत्यक्षं दृश्यते अलात चक्रम् अनुमानाच्च गम्यते नैतदस्ति यथा एकस्मिन् बृहत् पात्रे कश्चन तावत् बालः एवं प्रत्यक्षादपि अनुमान बलीयस्य प्रत्यक्षादपि अनुमानाकारस्य बलवत्वं वर्तते तद् यथा अन्यथा राजचक्रं संगे अपि एवमेव अत्र अन्यथा तद् यथा काल प्रत्यक्षं प्रति काल तद् यथा आलात चक्रं प्रत्यक्षं दृश्यते अनुमानाच्च गम्यते आलात चक्रम् अर्थात् एकस्मिन् काष्ठे लघुकाष्ठे तत्र दीर्घकाये काष्ठे तत्र यदा तस्य आवर्तनं क्रियते तदा उभयोः तार्थयोः कथम् अनयोः जीवनम् अग्रे तावत्
तत्र विचार भवति भवति प्रत्यक्षादपि अनुमान बलीयस्तु प्रत्यक्षादपि अनुमानस्य बलवत्वं भवति तद् यथा अलात् चक्रं प्रत्यक्षं दृश्यते अलात् चक्रं प्रत्यक्षतया दर्शनीयो भवति तो अग्रे तावत् एतस्मिन् विषये भाष्यकारः विचारयति भवति वै प्रत्यक्षादपि अनुमान बलीयस्त्वं प्रत्यक्षादपि अनुमानस्य बलवत्वं दृश्यते यथा तद् यथा अलात् चक्रं प्रत्यक्षं ते अनुमानाच्च गम्यते अलात् चक्रं प्रत्यक्षतया गृह्यते अनुमानात् तस्य प्रतीतिः भवति अत्र भवति इति विषये प्रतीकमादाय वदति अत्र भाष्यकारः अग्रे तावत् अत्र उच्यते अन्यथा अलात् चक्रं प्रत्यक्षं अनुमानाच्च गम्यते एतस्मिन् विषयेऽपि तत्र कैयटः प्रत्यय यद्यपि लटः अप्रयोगात् अप्रथमासामान्यकरणाभाव प्रत्यक्षनिश्चये तथापि प्रत्यक्षस्य अन्यथा सिद्धत्वात् लकाराप्रयोगनिमित्तत्वात् अभावग्राहिणः अत्र बाध्यत्वं भवति अन्यथा सिद्धेन तु सामान्यतः देशनानुमतेन लटः प्रथमासामानादिकरणावगमः इति तृतीयः पक्षः न हि अन्यथा देशस्य तदुत्पद्यते इति भावः इत्युक्तम् आशु संचाराचक्र भ्रांतिरुत्पद्यते रूप सह कारण स्पर्शस्य अनेक दिक्कस्य युगपत् अनन्यथा सिद्धानुमानेन प्रत्यक्षाभासः तेषां दृशे तदुक्तं भर्तृहरिणा वैयाकपदीये स्पर्श प्रबन्धस्तेन यथा चक्रस्य सन्ततः स्पर्श प्रबन्धः सन्ततः यथा चक्रस्य हस्तेन प्रतीयते न तथा लात चक्रस्य विच्छिन्नं दृश्यते इतत् तादृशं विच्छिन्नम् आलात चक्रस्य न कुत्रापि दृश्यन्ते इत्यर्थः। तो इत्थम् अग्रे विचारयन् भाष्यकारः कथयति कस्यचित् खल्वपि सकृत्कृतः अभिसम्बन्धः अत्यन्ताय कृतः भवति कस्यचित् खल्वपि सत्कृतः अभिसम्बन्धः सकृत्कृतः एकवारं कृतः सम्बन्धः अत्यन्ताय कृतो भवति बहुकालं यावत् तिष्ठति तद् यथा वृक्षपर्णयोः अयं वृक्षः इदं पर्णम् इति सम्बन्धः स तद्विदेशस्थस्यापि तत्र दृष्ट्वा जानाति वृक्षस्य इदं पर्णं सम्यक् जानाति किं पुनः अयं परिउदासः यत् अन्यत् प्रथमा समानाधिकरणादिति आहोषित प्रसज्य प्रतिषेधः प्रथमा समानाधिकरणेन इति अत्र अप्रथमा समानाधिकरण इत्यत्र यः प्रसज्य प्रतिषेधः तत्कीदृशः अथवा परिदासः स वर्तते किम् अस्ति परिदासो वा प्रसज्य प्रतिषेधो वा इति विषये अत्र चिन्तनं वर्तते किं पुनरं परिउदासः यत् अन्यत् प्रथमा समानाधिकरणादिति अथवा प्रसज्य प्रतिषेधः प्रथमा समानाधिकरणेन किमत्र वर्तते कैयटः कथयति यद्यपि प्रसज्य प्रतिषेधे वाक्यभेदात् गौरव प्रसंगः यतो हि प्रसज्य प्रतिषेध वाक्यभेदः भवति इति कृत्वा गौरवं भवति अतः अत्र प्रसज्य प्रतिषेधस्य चिन्तनं कथं कृतं कैयटेन भाष्यकारेण तदा उच्यते तथापि लक्ष्यसिद्धे शास्त्रे क्वचित् असौ अंगीकृतः क्वचित् तत्र निपातनात् असमर्थ समास इति प्रतिषेधे यद्यपि असमर्थं भवति तथापि अत्र अंगीकृतः वर्तते लक्ष्यसिद्धे प्रश्नः भवति कस्यात्र विशेषः कः विशेषः अत्र भवति उच्यते लटः शत्रुशनशानि च प्रथमा समानाधिकरण इति चेत् प्रत्ययोत्तरपदयोः रूप प्रत्योत्तरपदयोः उपसंख्यानम् इति वार्तिकम् लटः शास्त्रशानज प्रथमा समानाधिकरणे चेत् प्रत्ययोत्तरपदयोः उपसंख्याने कर्तव्यम् उपसंख्यानं कर्तव्यं प्रत्योत्तरपदयोः इत्यस्य उपसंख्यानं करणीयम् यथा कौर्वतः पाचतः
कुर्वद्भिः पचत भक्तिः कुर्वाण भक्तिः पचमान भक्ति इत्यत्र कौर्वता कुर्वत शब्दात् कुर्वतः देवदत्तस्य अपत्यम् इति विग्रहे सापेक्षात् अत्र तद्धितः नोत्पद्यते। एवं तत्र पचतः देवदत्तस्य अपत्यम् इत्यापि तथैव पाचतः इति रूपं कुर्वन्ति भक्तिः यस्य इति कुर्वत् भक्तिः एवं तत्र पचन्ति भक्तिः यस्य इति पचत् भक्तिः कुर्वाणा भक्तिः यस्य इति कुर्वण भक्तिः पचमाना भक्तिः यस्य इति पचमान भक्तिः अत्र कुर्वतो देवदत्तस्य अपत्यम् इत्यसापेक्षता तद्धितः नोत्पन्नः स्यात्। एवं पदान्तर निरपेक्षे च पदान्तरेण सामान्याधिकरण्याभावात् अत्र आदेश प्रसंगः भवितुमर्हति। कुर्वद्भक्ति इत्यत्र षष्ठी समासः कुर्वतः भक्ति कुर्वत् भक्तिः पचतः भक्तिः इति पचत भक्तिः कुर्वाणः भक्तिः कुर्वाणस्य भक्तिः पचत एवं कुर्वाण भक्तिः पचमानस्य भक्तिः इति पचमनोति सर्वत्र षष्ठी समासः। तो समानाधिकरण मात्रे प्रसज्य प्रतिषेधे दोषः न भवति इति विचारः अत्र आगतः। अग्रे तावत् अत्र भाष्यकारः कथयति अस्तु तर्हि प्रसज्य प्रतिषेधः प्रथमानासमानाधिकरणे न इति एवं भवतु प्रथमा समानाधिकरणे न भवतु इति प्रसज्य प्रतिषेधः। तर्हि किं दोषः कः दोषः स्यात् तत्र उच्यते प्रथमा प्रतिषेधे उत्तरपदे आदेशानुपत्तिः प्रथमा प्रतिषेधे उत्तरपदे आदेशयोः अनुपपत्तिः से कुर्वती चासो भक्तिश्च कुर्वत् भक्तिः पचत् भक्तिः कुर्वाण भक्तिः पचमान भक्तिः ये चाप्येते सामान्याधिकरण वृत्तया तद्धिताः ते शत्रुशांसो न प्राप्नुतः। कुर्वत्तरः पचत्तरः कुर्वाणतरः पचमानतरः कुर्वद्रूपः पचद्रूपः कुर्वाणरूपः पचमानरूपः कुर्वत्कल्पः पचत्कल्पः कुर्वाणकल्पः पचमानकल्पः इत्यादौ अपि तथैव अत्र प्रत्ययः न भवेयुः इति उच्यते। अत्र देवदत्तादिना पदान्तरेण सामान्याधिकरणत्र आदेशस्य अप्रसंगः स्यात्। पूर्वस्य विपक्षे एव अयं दोषः आगतः। अग्रे तत्र कथयति सिद्धं तु प्रत्ययोत्तरपदयोश्चेति वचनात् प्रत्ययोत्तरपदयोः सूत्रं वर्तते तो सिद्धमेतत् कथं प्रत्ययोत्तरपदयोः शत्रुशानचो भवतः इति वक्तव्यम्। प्रत्ययोत्तरपदयोश्च शत्रुशानचो भवतः इति तत्र वदामः। सिद्धमेतत् कथं प्रत्ययोत्तरपदयोः शत्रुशानचो भवतः इति वक्तव्यम्। अतः अत्र दोषः न भवति इति भाष्यकारेण समाहितम्। तत्र समाधान विषये तत्र चिन्त्यते तत्र प्रत्ययस्य आदेश निमित्तत्वात् अप्रसिद्धि तत्र प्रत्ययस्य अर्थात् शत्रु प्रत्यय शानस्य प्रत्ययस्य आदेश निमित्तत्वात् अप्रसिद्धि अत्र आदेश निमित्तत्वात् अत्र प्रसिद्धि स्यात्। आदेश निमित्तस्य प्रत्ययः प्रत्यय निमित्तश्च आदेशः प्रत्ययः कथं भवति आदेश निमित्तः आदेशं निमित्तीकृत्य प्रवर्तते आदेशः कथं भवति प्रत्ययं निमित्तीकृत्य प्रवर्तते। फलतः अत्र आदेश निमित्तः प्रत्ययः प्रत्यय निमित्तश्च आदेशः एवं अत्र अन्योन्याश्रय दोषस्य प्रसंगः भवति तदितरेतर क्षयं भवति किन्तु अत्र एवं अस्ति। तर्हि अत्र उच्यते यत्र आदेश निमित्तः प्रतिप्रतिनिश्च आदेशः इतरेतराश्रयं भवति अर्थात् अन्योन्याश्रय दोषः भवति। अन्योन्याश्रय दोषस्य सत्त्वात् अत्र कार्याणि न स्युः इतरेतराश्रयाणि न प्रकल्पन्ते तदा उच्यते उत्तरपदस्य सुबन्त निमित्तत्वात् शत्रुशानचो अप्रसिद्धि उत्तरपदस्य च सुबन्त निमित्तत्वात् तत्र शत्रुशानचो अप्रसिद्धि स्यात्। उत्तरपद निमित्तः सुप् सुनिमित्तं च उत्तरपदम् तदितरेतराश्रयं भवति इति श्राण्य प्रकल्पते इति द्वितीयः अत्र अन्योन्याश्रय दोष उपस्थितः भवति। अनयोः समाधानं भगवान् भाष्यकारः कथयति नवालकारस्य कृत्वात् प्रातिपदिकत्वं तदाश्रम प्रत्ययविधानम् अत्र अयं दोषः न। किं कारणं लकारस्य कृत्वात् यः लकारः लडादि लकाराः ये सन्ति ते कृत्संज्ञकाः वर्तन्ते। लकारस्य कृत्वात् तर्हि तस्य प्रातिपदिकसंज्ञा भवति लकारः कृत्
कृत प्रातिपदिकम इति प्रातिपदिक संज्ञा स्यात् तदाश्रयं प्रत्यय विधानम् प्रातिपदिकाश्रया स्वादुत्पत्तिर भविष्यति इत्थं तत्र तात्पर्यं वर्तते। तिङ्गादेशात् सुवुत्पत्तिः तिङ्गादेशः क्रियतां सुवुत्पत्तिरिति परत्वात् सुवुत्पत्तिर् भविष्यति। तस्मात् उत्तरपद प्रसिद्धिः तस्मात् उत्तरपदस्य अत्र प्रसिद्धिः भविष्यति। तदा उच्यते इहापि तर्हि उत्तरपदे प्रसिद्धे उत्तरपदे शत्रुशानचो भविष्यतः। यदा उत्तरपदे प्रसिद्धः भवति तदा उत्तरपदे शत्रुशानचो भविष्यतः अत्र वर्तते। तर्हि इहापि भवति तर्हि इहापि तर्हि तिङ्गादेशासु उत्पत्तिः पचति पठति। अग्रे तत्र उच्यते अस्त्यत्र विशेषः। कः विशेषात्र अस्ति? नित्यः अत्र तिङ्गादेशः। तिङ्गादेशः अर्थात् तत्र तिङ्रूपः यः आदेशः सः नित्यः। उत्पन्नेऽपि सुप्राप्नोति अनुत्पन्नो प्राप्नोति। नित्यत्वात् तिङ्गादेशे कृते सुवुत्पत्तिर्नित्यत्वात् तिङ्गादेशे पूर्वं जाते अत्र सुवुत्पत्तिर्न भविष्यति। अत्र एतत् दूषणं दीयते। इहापि तर्हि नित्यत्वात् तिङ्गादेशः स्यात्। कुर्वद् भक्तिः पचत् भक्तिः कुर्वाण भक्तिः पचमान भक्तिः अत्रापि तत्र तिङ्गादेशः स्यात्। उच्यते अस्त्यत्र विशेषः। अत्र कश्चन विशेषः वर्तते। शत्रुशानचौ तिङ्गापवादौ तौ चात्र निमित्तवन्तौ अर्थात् तिङ्गः प्रवादतः शत्रुशानचौ भवतः न च वाद विषये उत्सर्गः विनिविशते। वाद विषये उत्सर्गशास्त्रस्य अभिनिवेशः न भवति। यतोहि तत्र परिभाषा वर्तते। पूर्वं हि अवादाः विनिविशन्ते पश्चात् उत्सर्गः। पूर्वम् अवादशास्त्रस्य प्रवृत्तिः भवति अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः भवति। तथैव उत्सर्गशास्त्रस्य कुत्र प्रवृत्तिः भवति कया रीत्या भवति? अपवाद विषयं प्रकल्प्य प्रकल्प च वाद विषयं ततः उत्सर्गः अभिनिविशते इति कथितं वर्तते। न तावत् तत्र कदाचित् तिङ् भवति अवादौ शत्रुशानचौ प्रतीक्षेते प्रतीक्षते। अत्र एतदपि समाधानं जातं यत् न तावदत्र क्वचित् तिङ्गं प्रति तत्र आशङ्कितं भवति। अस्माकम् अत्र विषयः तत्र कैयटस्य उद्योतकारस्य अत्र समाधानं वर्तते। उत्तरपदरूपनिमित्तस्य सम्पन्नत्वात् अवादत्वेन शत्रुशानचौ उत्तरपदरूपनिमित्तस्य सम्पन्नत्वात् अवादत्वेन अत्र शत्रुशानचोरेव प्रवृत्तिः भवति। अर्थात् शत्रुशानचौ एतौ तत्र आदेशो भवतः। प्रश्नः भवति तत्र तदेतत् क्व सिद्धं भवति? उच्यते यत्र सामान्यात् उत्पत्तिः भवति तत् सिद्ध्यति। यत्र हि विशेषात् भवति अत इय तर्हि इतरेतराश्रयमेव तत्र भवति। उच्यते वीक्षमाणस्य अपत्यं वैक्षमाणि इति एतद् उदाहरणम्। इह शत्रुशानचौ प्राप्नतः पचतितरां जलपतितरां पचति रूपं जलपति रूपं पचति कल्पं जलपति कल्पम् इत्यादि पठति जपति इत्यादि तत्र प्रयोगाः अत्र दत्ताः भवन्ति। अतएव अत्र उच्यते तदेतत् क्व सिद्धं भवति यत् सामान्यरूपे यत्र विशेषात् अति इतरेतराश्रयमेव भवति। वीक्षमाणस्य अपत्यं वैक्षमाणि यत्र अति यत्र इय आदेशः भवति। ईज शत्रुशानचौ प्राप्नतः पचतितरां जलपतितरां पचति रूपं जलपति रूपं पचति कल्पं जलपति कल्पं पचति पठति इत्यादि तेषां विषये कैयटः कथि अत्र अकृते शत्रुशानचौ अकृते शानचि आकारान्तत्वाभात् इयः अप्रसंगः इयत्र अप्रसंगः पचतितरां तिङ्गश्च इति एतत्तु लकारार्थं स्यात् अपचतरम् इत्यत्र पचति इति अत्रापि लस्य कृत्वा सुप्युत्पन्ने प्रत्यये विधीयमानः आदेशः स्यात्। तिङां तु लीडादयः अवकाशाः। एवं रूपेण कैयटः अपि एतस्य विषये स्वकीयं मतम् अत्र प्रस्तुतवान्। किं भवति इति तावत् प्रश्नः भवति। नन्वोर्विभाषा इत्यनेन विभाषा इत्यस्य अनुवृत्तिं विधाय
व्यवस्थित विभाषां कृत्वा यद व्याख्यानं भवता अत्र कृतं वर्तते तद तादृशः विचारः किं स्वीकरणीयः तत्तर्हि वा वचनं कर्तव्यम्। भाष्यकारः कथयति न कर्तव्यं प्रकृतम् अनुवर्तते अत्र अर्थात वा इत्यस्य अनुवृत्तिः आवश्यकता नास्ति। नन्नोर्विभाषा इति सूत्रात् यद् विभाषा तदनुवर्तते यदि तदनुवर्ते वर्मालेति लडपि तत्र विकल्पेन प्राप्नोति तदा कहते संबंधम अनुवर्तिष्यते। नन्नोर्विभाषा पुरुलिंगि चास्मे विभाषा वर्तमाने लट पुरुलिंगि चास्मे विभाषा लटः शत्रुशानचौ विभाषा पुरुलिंगि चास्मे इति निवृत्तम्। एवं रूपेण अत्र विभाषायाः सम्बन्धः स्वीकर्तुं शक्यते। तेन उक्ताः प्रयोगाः अत्र सिद्धाः स्युः न तर्हि इदानीं प्रथमा सामान्याधिकरण इति वक्तव्यम् भवति तदा उच्यते नहीं वक्तव्यं च। किं प्रयोजनं नित्यार्थ अप्रथमानासरण नित्यौ शास्त्रप्रवृत्तो यथा स्यात् तादृशं वचनं क्व तर्हि इदानीं विभाषा इत्यस्य सम्बन्धः कुत्र भवति उच्यते प्रथमान समाधिकारणे पचन पचतीति पचमानः पचते इत्यादौ एतस्य तत्र स्वरूपं जायते अनया रीत्या इत्थं लटः शत्रुशान् प्रथमा समानाधिकरणे इति सूत्रस्य व्याख्यानं सम्पद्यते। एवमेव तत्र सूत्रं भवति लक्षणहेतवोः क्रियायाः इति यत् सूत्रं भवति एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे कथं भवति तत्र उच्यते। अत्र काशिकाकारः कथयति यत लक्ष्यते चिन्हते येन तल्लक्षणम् लक्ष्यते चिन्हते येन तल्लक्षणम् जनकः हेतुः अत्र धात्वर्थ विशेषणं चैत धात्वर्थ विशेषणं भवति लक्षणे हेतौ चाथ वर्तमानात् धातोः परस्य लटः शत्रुशानचौ आदेशो भवतः तौ चेत लक्षण हेतु क्रिया विषयो भवतः इति एतस्य सूत्रस्य अर्थः तत्र काशिकाकारेण विहितः। लक्षणे शयाना भुञ्जते यवनाः इति उदाहरणम् अत्र वर्तते। अत्र हेतौ वर्तते तिष्ठन्तः अनुशासति गणकाः अत्रापि अत्र क्रिया विषयः वर्तते। हेतु विषय अत्र अर्जयन् वसति अर्थ वासे हेतुः अर्जनम् अधीयानः वसति वासे हेतुः अधीयान। एवं अग्रे तत्र काशिकाकारः विचारयति लक्षण हेतुः इति किं यत्र हेतुर् नास्ति पचति पठति क्रियाया इति किं द्रव्यगुणयोर्माभूत् यः कंपते सः अश्वत्थः यदुप्लवते तल्लघु यन्निषीदति तद्गुरु तल्लक्षण हेतुरिति निर्देशः पूर्व निपात व्यभिचार लिंगम इति एवं रूपेण एतस्य व्याख्यानम् अत्र ग्रन्थे कृतं वर्तते। भाष्यकारः अपि अत्र एतत् वार्तिकम् उत्थाय व्याख्याति लक्षणहेतुः क्रियायाः गुण उपसंख्य लक्षणहेतुः क्रियायाः गुणः उपसंख्यानं कर्तव्यं गुण इत्यत्र तिष्ठन् मूत्रेति गच्छन् भक्षेति एवं तत्र गुणविषये अत्र कथनं भवति। अत्र गुणशब्देन अत्र साधनं कारकम् अत्र गृह्यते। तिष्ठन् मूत्रेति यदा स्थानादिना मूत्रादिक्रिया लक्ष्यते तदा सूत्रेण आदेश्यते यदा तु कारकं लक्ष्यते तदर्थम् इदं वचनं बहुषु मूत्रेषु को देवदत्तः इत्युक्ते इत्यादियुक्ते तत्र किं भवति अत्र एवं अत्र तिष्ठन् मूत्र इत्यादि यदा स्थानादिना मूत्रादि क्रिया लक्ष्यते तदा सूत्रेणैव आदेश सिद्धि भवति। यदा तु कारकं लक्ष्यते तदर्थम् इदं वचनं स्वीकरणीयं। बहुषु मूत्रेषु को देवदत्तः इत्युक्ते यः तिष्ठन् मूत्रयति इति प्रश्ने देवदत्तः अत्र लक्ष्यते अथवा अशोचादिगुणः तस्य गृह्यते। तो इत्थं यद्यपि एतस्मिन् सूत्रे व्याख्यानम् अधिकं वर्तते इति कृत्वा सर्वोऽपि
सूत्रविशेषः अयम् अद्यैव तस्य न व्याख्यायते अयम् एतं सूत्रं श्वः एतस्मिन् विषये वयं विचारं कर्ता स्मः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।